कोशः कोशस्य अन्तः लेखनी अस्ति। कोशस्य अन्तः लेखनी अस्ति। कोशात् बहिः लेखनीं स्वीकरोमि। पेटिका पेटिकायाः अन्तः गन्धवर्तिका अस्ति। पेटिकायाः अन्तः गन्धवर्तिका अस्ति। गन्धवर्तिकां बहिः स्थापयामि। पेटिका पेटिकायाः अन्तः किम् अस्ति इति पश्यामः वा। पेटिकायाः अन्तः किम् अस्ति। पेटिकायाः अन्तः पुस्तकम् अस्ति। पेटिकायाः अन्तः किम् अस्ति। पेटिकायाः अन्तः धनम् अस्ति। पेटिकायाः अन्तः आभरणम् अस्ति। आभरणम् पेटिकायाः अन्तः किमपि नास्ति। अन्या कापि वदति वा पेटिकायाः अन्तः किम् अस्ति। पेटिकायाः अन्तः वायुः अस्ति। पश्यामः अहमेव पेटिकायाः अन्तः किमस्ति इति पश्यामि। भवन्तः जागरूकाः भवन्तु। ओ पेटिकायाः अन्तः अन्या काचित् पेटिका अस्ति। पश्यामः सुन्दरी पेटिका। अस्याः अन्तः किमस्ति पश्यामः वा। धैर्येण पश्यामः। पेटिकायाः अन्तः कुञ्चिका अस्ति। पेटिकायाः अन्तः कुञ्चिका अस्ति। अहो बहिः कोऽपि शब्दं करोति। विशाल कः आगतवान् पश्यतु। अस्तु आगच्छतु। इदानीं बहिः अन्तः अनयोः एकम् अभ्यासं कुर्मः। अत्र एकस्य गृहस्य चित्रमस्ति। गृहस्य अन्तः किमस्ति, गृहात् बहिः किमस्ति इति क्रमशः एकैकः एकैकं वाक्यं वदतु। भवती वदतु। गृहस्य अन्तः महिला अस्ति। उत्तमम्। गृहात् बहिः कुक्कुरः अस्ति। उत्तमम्। गृहस्य अन्तः चित्रम् अस्ति। उत्तमम्। गृहात् बहिः धेनुः अस्ति। उत्तमम्। गृहात् बहिः नारिकेलवृक्षः अस्ति। समीचीनम्। गृहस्य अन्तः मार्जालः अस्ति। उत्तमम्। गृहात् बहिः सोपानम् अस्ति। भवन्तः इदानीं भवतां गृहस्य अन्तः किमस्ति, बहिः किमस्ति इति वाक्यानि वदन्ति वा। मम गृहात् बहिः आम्रवृक्षः अस्ति। मम गृहात् बहिः क्रीडाङ्गणम् अस्ति। समीचीनम्। मम गृहस्य अन्तः पीठम् अस्ति। मम गृहस्य अन्तः सङ्गणकम् अस्ति। मम गृहस्य अन्तः दूरदर्शनम् अस्ति। समीरः वाक्यं वदतु। मम गृहस्य अन्ते पाकशाला अस्ति। गृहस्य अन्तः पाकशाला अस्ति। उत्तमम्। मम गृहात् बहिः तृणानि सन्ति। मम गृहस्य अन्तः देवमन्दिरम् अस्ति। मम गृहस्य अन्तः स्नानगृहम् अस्ति। समीचीनम्। मम गृहात् बहिः मृगालयः अस्ति। उत्तमम्। मम गृहात् बहिः मार्गः अस्ति। मम गृहस्य अन्तः दूरवाणी अस्ति। अधुना एकम् अभ्यासं कुर्मः। लालकृष्णस्य गृहम् अस्ति। तस्य गृहस्य अन्तः किमस्ति,
बहिः किम् अस्ति इति अत्र लिखितमस्ति। एतस्य आधारेण वयं वाक्यानि वदामः। उदाहरणार्थं गृहस्य अन्तः उत्पीठिका अस्ति, गृहात् बहिः आम्रवृक्षः अस्ति। वदन्तु, गृहस्य अन्तः उत्पीठिका अस्ति, गृहात् बहिः आम्रवृक्षः अस्ति। गृहस्य अन्तः अतिथिप्रकोष्ठः अस्ति, गृहात् बहिः उद्यानम् अस्ति। पूजास्थानं कार्यानम्, गृहस्य अन्तः पूजास्थानम् अस्ति, गृहात् बहिः कार्यानम् अस्ति। स्नानगृहं शुनकः, गृहस्य अन्तः स्नानगृहम् अस्ति, गृहात् बहिः शुनकः अस्ति। शयनप्रकोष्ठः शौचालयः, गृहस्य अन्तः शयनप्रकोष्ठः अस्ति, गृहात् बहिः शौचालयः अस्ति। आसन्दः नारिकेलवृक्षः, गृहस्य अन्तः आसन्दः अस्ति, गृहात् बहिः नारिकेलवृक्षः अस्ति। कपाटिका क्रीडाङ्गणम्, गृहस्य अन्तः कपाटिका अस्ति, गृहात् बहिः क्रीडाङ्गणम् अस्ति। दूरदर्शनं गोशाला, गृहस्य अन्तः दूरदर्शनम् अस्ति, गृहात् बहिः गोशाला अस्ति। भित्तिघटी कूपः, गृहस्य अन्तः भित्तिघटी अस्ति, गृहात् बहिः कूपः अस्ति। पाकशाला मार्गः, गृहस्य अन्तः पाकशाला अस्ति, गृहात् बहिः मार्गः अस्ति। उत्तमं, बहु सम्यक् अभ्यासः। गृहस्य अन्तः प्रकोष्ठः अस्ति, मम गृहस्य अन्तः सङ्गणकम् अस्ति, मम गृहस्य अन्तः सङ्गणकम् अस्ति, मम गृहस्य अन्तः दूरदर्शनम् अस्ति, गृहस्य अन्तः महिला अस्ति, मम गृहात् बहिः क्रीडाङ्गणम् अस्ति, मम गृहात् बहिः तृणानि सन्ति, मम गृहात् बहिः मृगालयः अस्ति, मम गृहात् बहिः मार्गः अस्ति, अन्तः कः अस्ति? अन्तः कोऽपि अस्ति वा? अहो, सर्वे बहिः गतवन्तः इति चिन्तयामि। अस्तु, आवां गच्छाव। अस्तु। अन्तः कः अस्ति? अन्तः कोऽपि अस्ति वा? हरि ओम्, सम्पादकमहोदय अस्ति वा? नास्ति, सः बहिः गतवान् अस्ति। एवं वा, भवतु, अहं पुनः दूरवाणीं करोमि। धन्यवादः। नास्ति, सः बहिः गतवान् अस्ति। विजयकुमारसिंहः अस्ति वा?
आम् अन्तः अस्ति। धन्यवादः। आम् अन्तः अस्ति। आम् अन्तः अस्ति। बुद्धिर्बलं यशोधैर्यं निर्भयं त्वं मनोहिता अजार्यं वा पटत्वं च हनुमस्मरणाद् भवेत्। आचार्ये अन्तः आगच्छामि वा? आगच्छतु। यदि पुनः विलम्बेन आगच्छति तर्हि अन्तः न प्रवेशयामि। अन्तः न प्रवेशयामि। अन्तः न प्रवेशयामि। अहम् इदानीम् एकां कथां श्रावयामि। पुरा भारद्वाजः इति कश्चन महर्षिः आसीत्। तस्य आश्रमे भारतवर्षस्य अनेकेभ्यः स्थानेभ्यः आगताः छात्राः पठन्ति स्म। सः सर्वान् समानरीत्या पश्यति स्म। प्रीत्या प्रेम्णा विद्यायाः दानं करोति स्म। भारद्वाजः वृद्धः सञ्जातः। एकदा ब्रह्मा भारद्वाजस्य आश्रमं प्रति आगतवान्। ब्रह्मा पृष्टवान्, भोः महर्षे, भवान् अस्मिन् वयसि अपि छात्रान् पाठयन् अस्ति, भवतः आयुः समाप्तमस्ति, भवतः क्रियाशीलतां दृष्ट्वा तुष्टोऽस्मि अहं। भवते पुनः शतवर्षाणाम् आयुः यौवनञ्च भवते ददामि। ब्रह्मणः वचनं श्रुत्वा आश्रमवासिनः सर्वेऽपि सन्तुष्टाः। अनेकेभ्यः प्रदेशेभ्यः पुनः छात्राः भारद्वाजस्य आश्रमं प्रति आगताः। सर्वान् छात्रान् भारद्वाजः श्रद्धया पाठितवान्। आश्रमे उपनिषत् विषये, शास्त्रादिविषये चर्चा समुत्पन्ना। एवमेव शतं वर्षाणि अतीतानि। पुनः कदाचित् ब्रह्मा आश्रमम् आगतवान्। तेजस्वी भारद्वाजः तं नमस्कृतवान्। ब्रह्मा पृष्टवान्, भोः महर्षे, भवान् भवते अहं शतं वर्षाणि आयुः दत्तवान्, भवान् तस्य सदुपयोगं कथं कृतवान्? तदा भारद्वाजः वदति, अध्ययनम् अध्यापनञ्च मया कृतं, बहवः शिष्याः मया पाठिताः। ब्रह्मा तस्य वाक्यं श्रुत्वा पुनः पृच्छति, भवते पुनः शतवर्षाणाम् आयुः ददामि चेत् भवान् किं करिष्यति? तदा भारद्वाजः वदति, पुनः अध्ययनम् अध्यापनञ्च करिष्यामि इति। ब्रह्मा पृच्छति, किं भवते पत्नीपुत्रादयः नावश्यकाः? किं भवान् सुखं न अभिलषति? तदा भारद्वाजः वदति, भोः भगवन्, शिष्याः एव मम पुत्राः, वेदपरम्परा एव मम सुखं। वेदपरम्परायाः संरक्षणाय पुनः अपि अहं शतवर्षाणि यापयामि। तत्रैव मम सुखं, मम आनन्दः, मम सन्तोषः अस्ति। तदा ब्रह्मा महात्मन् कीर्तिमान् भवतु इति आशिषा अनुगृह्य प्रतिगतवान्। अहो, भारद्वाजस्य अनुकरणीया निःस्पृहता! कथायाः अर्थं ज्ञातवन्तः खलु? धन्यवादः। नमो नमः। नमो नमः।